शान्तामीश्वरार्धशरीरिणीम् अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीम् जन्ममृत्युजरारातीतां जन्ममृत्युजरपहां क्षेत्रज्ञशक्तिनिलयां परमाकाशमध्यगाम् ब्रह्मेन्द्रविष्णुनमितामष्टमूर्त्याङ्गिनीमयां प्रधानपुरुषातीतां सावित्रीं वेदमातरम् ऋग्यजुस्सामनिलयां ऋज्वीं कुण्डलिनीं परां विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां विश्वसंहारकरणीं विश्वमाया प्रवर्तिनीं सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं पाहि मां देवदेवेशी शरणागतवत्सले नान्यागतिर्महेशानि मम त्रैलोक्यचन्दिते त्वं माता मम कल्याणी पिता सर्वेश्वरः शिवः सृष्टोऽहं त्रिपुरघ्नेन सृष्टयर्थं शङ्करप्रिये विविधा च प्रजा सृष्टा न वृद्धिमुपयान्ति ताः ततः परं प्रजा सर्वा मैथुनप्रभवाः किल संवधयितुमिच्छामि कृत्वा सृष्टिमतः परं शक्तिनी खलु सर्वासां त्वत्तः सृष्टिः प्रवर्तते नैव सृष्टं त्वयि पूर्वं शक्तिनी युत्कलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात् त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थं मंसेनैकेन शाश्वती मम पुत्रस्य दक्षस्य पुत्री भव शुचिस्मिते प्रार्थिता वै तदा देवी ब्रह्माणा मुनिपुङ्गवाः एकां शक्तिं भूयोर्मज्जा ससर्जात्मसमप्रभाम् आहतां प्रहसन्वेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरु तस्य यदेप्सितम् आदाय शिरसा शम्भोराज्ञां सा परमेश्वरी अभवत्तक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराज्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति ह्यनः श्रुतिः ततः प्रभृति विप्रेन्द्र मैथुनप्रभवा प्रजाः एवं वह कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि सन्ततिस्तस्य वर्धते त्वां नमामि शिवां शान्तामीश्वरार्धशरीरिणीम् अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीम् जन्ममृत्युजरारातीतां जन्ममृत्युजरपहां क्षेत्रज्ञशक्तिनिलयां परमाकाशमध्यगाम् ब्रह्मेन्द्रविष्णुनमितामष्टमूर्त्याङ्गिनीमयां प्रधानपुरुषातीतां सावित्रीं वेदमातरम् ऋग्यजुस्सामनिलयां ऋज्वीं कुण्डलिनीं परां विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां विश्वसंहारकरणीं
విశ్వమాయా ప్రవర్తినీం సర్గస్థిత్యంతకరిణీం వ్యక్తావ్యక్తస్వరూపిణీం పాహి మాం దేవదేవేశి శరణాగతవత్సలే నాన్యాగతిర్మహేశాని మమ త్రైలోక్యచందితే త్వం మాతా మమ కళ్యాణి పితా సర్వేశ్వరः శివः సృష్టోహం త్రిపురఘ్నేన సృష్టయర్థం శంకరప్రియే వివిధా చ ప్రజా సృష్టా న వృద్ధిముపయాంతి తాః తతః పరం ప్రజా సర్వా మైథునప్రభవాः కిల సంవదయితుమిచ్చామి కృత్వా సృష్టిమతః పరం శక్తిని ఖలు సర్వాసాం త్వత్తః సృష్టి ప్రవర్తతే నైవ సృష్టం త్వయి పూర్వం శక్తిని యుత్కలం శివే సర్వేషాం దేహినాం దేవి సర్వశక్తి ప్రదాయిని త్వమేవ నాత్ర సందేహస్తస్మాత్ త్వం వరదా భవ మమ సృష్టి వివృద్ధ్యర్థం మంసేనైకేన శాశ్వతే మమ పుత్రస్య దక్షస్య పుత్రీ భవ శుచిస్మితే ప్రార్థితా వై తదా దేవి బ్రహ్మాణా మునిపుంగవాః ఏకాం శక్తిం భూయోర్మధ్య ససర్జాత్మసమప్రభాం आहतां प्रहसन्वेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरुतस्य यदेप्सितम् आदाय शिरसा शम्भोराज्ञां सा परमेश्वरी अभवत्तक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराज्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति ह्यनः श्रुतिः ततः प्रभृति विप्रेन्द्र मैथुनप्रभवा प्रजाः एवं वह कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि सन्ततिस्तस्य वर्धते त्वां नमामि शिवां शान्तामीश्वरार्धशरीरिणीम् अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीम् जन्ममृत्युजरारातीतां जन्ममृत्युजरपहां क्षेत्रज्ञशक्तिनिलयां परमाकाशमध्यगां ब्रह्मेन्द्रविष्णुनमितामष्टमूर्त्याङ्गिनीमयां प्रधानपुरुषातीतां सावित्रीं वेदमातरम् ऋग्यजुस्सामनिलयां ऋज्वीं कुण्डलिनीं परां विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां विश्वसंहारकरणीं विश्वमाया प्रवर्तिनीं सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं पाहि मां देवदेवेशि शरणागतवत्सले नान्यागतिर्महेशानि मम त्रैलोक्यचन्दिते त्वं माता मम कल्याणी पिता सर्वेश्वरः शिवः सृष्टोऽहं त्रिपुरघ्नेन सृष्टयर्थं शङ्करप्रिये विविधा च प्रजा सृष्टा न वृद्धिमुपयान्ति ताः ततः परं प्रजा सर्वा मैथुनप्रभवाः किल
संवधयितुमिच्छामि कृत्वा सृष्टिमतः परं शक्तिनी खलु सर्वासां त्वत्तः सृष्टिः प्रवर्तते नैव सृष्टं त्वयि पूर्वं शक्तिनी युत्कलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात् त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थं मंसेनैकेन शाश्वती मम पुत्रस्य दक्षस्य पुत्री भव शुचिस्मिते प्रार्थिता वै तदा देवी ब्रह्माणा मुनिपुङ्गवाः एकां शक्तिं भूयोर्मज्जा ससर्जात्मसमप्रभाम् आहतां प्रहसन्वेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरुतस्य यदेप्सितम् आदाय शिरसा शम्भोराज्ञां सा परमेश्वरी अभवत्तक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराज्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति ह्यनः श्रुतिः ततः प्रभृति विप्रेन्द्र मैथुनप्रभवा प्रजाः एवं वः कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि सन्ततिस्तस्य वर्धते त्वां नमामि शिवां शान्तामीश्वरार्धशरीरिणीम् अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीम् जन्ममृत्युजरारातीतां जन्ममृत्युजरपहां क्षेत्रज्ञशक्तिनिलयां परमाकाशमध्यगां ब्रह्मेन्द्रविष्णुनमितामष्टमूर्त्याङ्गिनीमयां प्रधानपुरुषातीतां सावित्रीं वेदमातरम् ऋग्यजुस्सामनिलयां ऋज्वीं कुण्डलिनीं परां विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां विश्वसंहारकरणीं विश्वमाया प्रवर्तिनीं सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं पाहि मां देवदेवेशी शरणागतवत्सले नान्या गतिर्महेशानि मम त्रैलोक्यचन्दिते त्वं माता मम कल्याणी पिता सर्वेश्वरः शिवः सृष्टोऽहं त्रिपुरघ्नेन सृष्टयर्थं शङ्करप्रिये विविधा च प्रजा सृष्टा न वृद्धिमुपयान्ति ताः ततः परं प्रजा सर्वा मैथुनप्रभवा किल संवधयितुमिच्छामि कृत्वा सृष्टिमतः परं शक्तिनी खलु सर्वासां त्वत्तः सृष्टिः प्रवर्तते नैव सृष्टं त्वयि पूर्वं शक्तिनी युत्कलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात् त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थं मंसेनैकेन शाश्वती मम पुत्रस्य दक्षस्य पुत्री भव शुचिस्मिते प्रार्थिता वै तदा देवी ब्रह्माणा मुनिपुङ्गवाः
ఏకాం శక్తిం భూయోర్మధ్యా ససర్జాత్మసమప్రభాం आहतां प्रहसन्वेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरुतस्य यदेप्सितम् आदाय शिरसा शम्भोराज्ञां सा परमेश्वरी अभवत्तक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराज्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति ह्यनः श्रुतिः ततः प्रभृति विप्रेन्द्र मैथुनप्रभवा प्रजाः एवं वह कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि सन्ततिस्तस्य वर्धते त्वां नमामि शिवां शान्तामीश्वरार्धशरीरिणीम् अनाद्यनन्तविभवां मूलप्रकृतिमीश्वरीम् जन्ममृत्युजरारातीतां जन्ममृत्युजरपहां क्षेत्रज्ञशक्तिनिलयां परमाकाशमध्यगां ब्रह्मेन्द्रविष्णुनमितामष्टमूर्त्याङ्गिनीमयां प्रधानपुरुषातीतां सावित्रीं वेदमातरम् ऋग्यजुस्सामनिलयां ऋज्वीं कुण्डलिनीं परां विश्वेश्वरीं विश्वमयीं विश्वेश्वरपतिव्रतां विश्वसंहारकरणीं विश्वमाया प्रवर्तिनीं सर्गस्थित्यन्तकरिणीं व्यक्ताव्यक्तस्वरूपिणीं पाहि मां देवदेवेशी शरणागतवत्सले नान्यागतिर्महेशानि मम त्रैलोक्यचन्दिते त्वं माता मम कल्याणी पिता सर्वेश्वरः शिवः सृष्टोऽहं त्रिपुरघ्नेन सृष्टयर्थं शङ्करप्रिये विविधा च प्रजा सृष्टा न वृद्धिमुपयान्ति ताः ततः परं प्रजा सर्वा मैथुनप्रभवा किल संवधयितुमिच्छामि कृत्वा सृष्टिमतः परं शक्तिनी खलु सर्वासां त्वत्तः सृष्टिः प्रवर्तते नैव सृष्टं त्वयि पूर्वं शक्तिनीयुत्कलं शिवे सर्वेषां देहिनां देवी सर्वशक्तिप्रदायिनी त्वमेव नात्र सन्देहस्तस्मात् त्वं वरदा भव मम सृष्टिविवृद्ध्यर्थं मंसेनैकेन शाश्वती मम पुत्रस्य दक्षस्य पुत्री भव शुचिस्मिते प्रार्थिता वै तदा देवी ब्रह्माणा मुनिपुङ्गवाः एकां शक्तिं भूयोर्मध्या ससर्जात्मसमप्रभाम् आहतां प्रहसन्वेक्ष्य देवीं विश्वेश्वरो हरः ब्रह्मणो वचनाद्देवी कुरुतस्य यदेप्सितम् आदाय शिरसा शम्भोराज्ञां सा परमेश्वरी अभवत्तक्षदुहिता स्वेच्छया ब्रह्मरूपिणी पुनराज्या पराशक्तिः शम्भोर्देहं समाविशत् अर्धनारीश्वरो देवो विभातीति ह्यनः श्रुतिः
ततः प्रभृति विप्रेन्द्र मैथुन प्रभवा प्रजाः एवं वह कथिता विप्रा देव्याः सम्भूतिरुत्तमा पठेद्यः शृणुयाद्वापि सन्ततिस्तस्य वर्धते इति सौरपुराणे पञ्चविंशत्यध्यायान्तर्गतौ ब्रह्मकृतौ गौरीस्तोत्रं सम्पूर्णम्।